ओम श्री गुरुभ्यो नमः। हरिः ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः जसादनं प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्र्यवतु। गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम अथ अथर्ववेदपारायणम् अथ अथर्ववेदस्य ब्रह्मगवीसूक्तम्। ओम अतिमात्रवर्धयन्तनो देवदिवस्पृशन् भृगुं हिंसित्वा सृजन्द्वया वैतहव्यापराभवन् ये बृहत्सामानमाङ्गिरसपर्यान् ब्राह्मणं जनाः ते त्वस्तेषामुभयादमभिस्तोकान्यावयद् ये ब्राह्मणं प्रत्यष्ठीवन्येवास्मिन् शुल्कमी शिरे असनस्ते मध्ये कुल्याया केशान् खादन्त आसते ब्रह्मगभिः पच्यमाना यावत्साभिविजङ्गाहे तेजो राष्ट्रस्य निर्हन्ति न वीरो जायते वृषा क्रूरमस्या आससानं दृष्टं ईशितमस्यते क्षीरं यदस्या पीयते तद्वै पितृषु किल्वीषम् गुरो राजा मन्यमानो ब्राह्मणं यो जिगत्सति परा तदशिच्यते राष्ट्रं ब्राह्मणो यत्र जीयते अष्टापदी चतुरक्षी चतुस्रोत्रा चतुर्हनु दिव्यास्या द्विजिह्वा भूत्वा सा राष्ट्रमवधूनुते ब्रह्मज्यस्य तद्वै राष्ट्रमाश्रावति नावं भिन्नामीवोदकम् ब्रह्माणं यत्र हिंसन्ति तद्राष्ट्रं हन्ति दुच्छुना तं वृक्ष्या अपसेधन्ति छायान्नो मोपगा इति यो ब्राह्मणस्य यद्धनामभिनारदमन्यते विषमे तदेवकृतं राजा वरुणो ब्रवीत् न ब्राह्मणस्य गाञ्जब्ध्वा राष्ट्रे जागार कश्चन न वैवता नवतयो या भूमिर्व्याधूनुता प्रजां हिंसित्वा ब्राह्मणेव संभव्यं पराभवन् यामृतयानुबध्नन्ति रुद्यं पदयोपानीं तद्वै ब्रह्मज्यते देवा उपस्तरणमब्रुवन् अश्रूणि कृपमाणस्य यानि जीतस्य वा मृतुः तं वै ब्रह्मज्यते देवा अपां भागमधारयन् येनामृतं स्तनयन्ति स्मश्रूणि येनोन्दते तं वै ब्रह्मज्यते देवा अपां भागमधारयन् तं वर्षं मैत्रावरुणं ब्रह्मज्यमभिवर्षति नास्मै समितिः कल्पते न मित्रन्नायते वसम्
अद अथर्ववेदस्य शत्रुसेनात्रासनं सूक्तम् ॐ उच्चैर्घोषो दुन्दुभिषत्वनायन्वानस्पत्यः सम्भूत उश्रियाभिः वाचं क्षृण्वानो दमयन् संचिह्नैव जेष्यन्नितं स्तनीः सिंह इवास्तानि ध्रुवयो बिबध्वो विकन्दनृषभो वासितामिव वृषा त्वं भद्रायस्ते सपत्ना ऐन्द्रस्ते सुष्मो अभिमादिशाः वृषे वयुथे सहसा विदानो गव्यन्नभिरूव सन्धनाजित् शुचाभिध्य हृदयं परेषां हित्वा ग्रामान् प्रच्युतायन्तु शत्रावः सञ्जयन्नृतना ऊर्ध्वा मायुर्गुष्या गृह्णानो बहुधा विचक्ष्व दैवीं वाचं दुन्दुभ आगूरस्व वेधा शत्रूणामुपहरस्व वेदाः दुन्दुभेर्वाचं प्रयता वदन्ति मा शृण्वति नाथितो घोषवृद्धा नारीपुत्रं धावतु हस्तगुष्या मित्री भीता समरे बधानाम् ऊर्वो दुन्दुभे प्रवदाभिषा वाचं भूम्याः पृष्ठे वदरोचमानः अमित्रसेनामभञ्जन्मानोद्युम्नं बददुन्दुभे सुनृतावत् अन्तेरे मे नवधिघोषो अस्तु बृधत्ते ध्वनयो यन्तु शिवम् अभिक्रन्दस्तनयोत्तिपानश्लोककृन्मित्रतुर्याय स्वर्धी देवीः कृतः प्रवदादिवाचमूर्धा सत्त्वनामायुधानि इन्द्रामेदी सत्त्वानो निह्वायस्वमित्रेरमित्रा अवाजङ्घनीः संक्रन्दानः प्रवदो धृष्णसेन प्रवे दगृदो बाहुधा ग्रामघोषी श्रेयो वनवानो वयुनान् विद्वान् कीर्तिं बहुभ्यो विहारद्विराजे श्रेयः केतो वसुजितिशय्यान् सङ्ग्रामजिदिवं शीतो ब्रह्मणासि अंशूनिभग्रावाधिशवणे अद्रिर्गव्यन्दुन्दुभेदे नृत्यवेदाः शत्रूणानीषाढभिमातिसाहो गवेषणः सहमाना उद्भित् वाग्वेव मन्त्रं प्रभारस्ववाचं सङ्ग्रामजित्याये सुमध्वदेह अच्युत समदो गविष्टो मृधो जेता पुर एतायोध्यः इन्द्रेण गुप्तोऽभिदधात् निच्चिक्षुरुद्ध्योतानोद्विषतो याहि शिवम् हरिः ओम्।